ओम गणानंदवा गणपति गो हवामहे प्रियानंदवा प्रियपति गो हवामहे निधिनंदवा निधिपति गो हवामहे वासो मम अहम जानि गर्भधमा त्वमजासि गर्भधम्मा हरे ओम बृहस्पति आदिजदर्जो हरे हादुमद्विभा तिक्रतु मज्जने को जदिदयच्चवसरे तप्रजा ततस्मा शूद्रपीडन् देहि चितरम् हरे ओम भद्रं कारणे देहि शृणुया मा देव भद्रं पश्येम क्षभिर्जतराः स्थिरैराङ्गे स्तुष्टुवा पुंसस्तनूभिर्व्यसे माहिदे वाहितं जदायुः सतमेन्नु शरदो अन्तिदेवा जतरा नश्चकरा जरशान्तनूनाम् पुत्रासो जत्रपितरो भवन्ति मानो मद्यारीरिघता निर्गन्तोः आदितिर्द्योरदितिरन्तरिक्षमदितिर्माता सपिता सपुत्रः विश्वे देवा आदितेः पञ्चजना आदितिर्जा तमादितिर्जनितवाम् द्योः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरपः शान्तिरोगधयः शान्तिः वनस्पतयः शान्तिर्विश्वे विश्वे देवाः शान्तिर्ब्रह्म। एक मिनट ऊपर बाप जी। हाँ आप गोल खबराओ एक जला लो भाई गोल मैट हो गुरु गोल नहीं मैट हो हाँ खबराओ હવે આપ બધા પોતપોતાનું સ્થાન ગ્રહણ કરી લો અને કોઈ ધક્કાધુક્કી મત કરો ભાઈ દરેકને બેસી જવા નમ્ર વિનંતી છે એમ કરો મંત્ર બોલો से काटे छोटी बीज संपूर्ण बयान दादी बैठ कर महाराज दत्तात्रेय का ભાઈ બધા બેસી જવા નમ્ર વિનંતી છે બહેનો દરેકના મોબાઈલની અંદર લાઈવ બતાવે છે ભાઈ પોતાના મોબાઈલની અંદર જોવો ખોટો ભીડભાડો મત કરો બેસી જાઓ બધા मन को क्या सोचो कि अपना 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 मतलब मन को क्या अपना प्रणाम का हाथ थोड़ी सदा शुद्धो में कर महाराज दत्तात्रेय का सारा सलाम कर प्रणाम सब पूरा गुरु गंगा गुरु का नारियल हाथ में जो